देवता। ॐ देहु शान्तिरन्तरिक्ष शान्तिः पृथिवी शान्तिराप शान्तिः ऋषभयः शान्तिर्वनस्पतयः सन्ति विश्वदेव सन्ति सर्वगु सन्ति शान्तिरेव सन्ति सामा शान्तिरेधि। नारायण को भक्ति भाव नमस्कार करो। ओम अपवित्र पवित्रो वा सर्वावस्थांगतोऽपि वा जः स्मरेत् पुण्डरीकाख्यं सवायाभ्यन्तरशुचिः। ॐ पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां पुण्डरीकाख्य सर्वपापहरो हरिः। ओम अस्य श्री भट्टमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः वपुर्देवता वक्षसपुत्रः श्रीमान् देवी प्रसाददेव शर्माहं ममास्य यजमानस्य काश्यपसपुत्रस्य शेषदेवदासस्य सपरिवारवर्गसहितस्य तथा च अस्य अनुष्ठानस्य समस्त सदस्या सहितस्य सुदीर्घं परमाय लाभाय सर्वबाधा विघ्नं निवारणाय रोग शत्रुं संहारणाय उत्तमां विद्यां उत्तमां बुद्धिं उत्तमां मानसिकतां अभिवर्तनपूर्वक विशेषतः यजमानस्य अस्य व्यावसायिक अनुष्ठानस्य प्रति सदा सर्वदा श्री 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 विश्व।